ॐकारं बिन्दुसंयुक्तं नित्यधायन्ति योगिना कामदं मोक्षदं चैव ॐकाराय नमो नमः नमन्ति ऋषयो देवा नमन्त्यप्सरसागणा नरानमंती देवेशं नकाराय नमो नमः महादेवं महात्मानं महाधाणं परायणं महापापहरं देवं मकारा जगन्नाथ लोपाणु ग्रहकारकं शिवमेकं पदं नित्यं शिकाराय नमो नमः वाहणं वृषभो यस्य वासुकी मे शक्तिधरं देवं वाकाराय नमो नमः यत्र यत्र स्थितो देवा सर्वव्यापी महेश्वरा यो गुरु सर्वदेवाना यका षडाक्षरमिदं स्तोत्रं यपठेच्छिवसन्निद्धो शिवलोकं बाह्णोति शिवेण सह मोदते इति उमा उमामहेश्वरसंवादे शिव